प्रिय भक्तों, महादेव की महिमा अपरंपार है जो किसी भी व्यक्ति के लिए समझ पाना आसान नहीं है। भगवान महादेव यदि किसी व्यक्ति पर अपनी कृपा कर दे तो उस व्यक्ति को निर्धन से धनवान बना देते हैं। महादेव को भोलेनाथ भी कहा जाता है क्योंकि वे सबसे भोले भगवान हैं और अपने भक्तों से बहुत जल्दी प्रसन्न हो जाते हैं। यदि आप अपने जीवन में भोलेनाथ भगवान की कृपा पाना चाहते हैं, उनका आशीर्वाद अपने जीवन में सदैव बनाए रखना चाहते हैं, अपने भविष्य को उज्जवल बनाना चाहते हैं, अपने घर परिवार में सुख शांति का माहौल देखना चाहते हैं, अपने घर में सदैव ही लक्ष्मी माता का वास रखना चाहते हैं तथा अपने माता पिता का अच्छा स्वास्थ्य एवं उनकी आयु में वृद्धि करने का वरदान पाना चाहते हैं, तो आज आप महादेव के इस छोटे से मंत्र का जाप करें, क्योंकि यह बहुत ही शक्तिशाली मंत्र है। यह मंत्र इतना प्रभावशाली है कि इसका जाप करते ही आपको इसका असर तुरंत दिखाई देने लगेगा। यह मंत्र अपने अंदर एक ऐसी चमत्कारी ऊर्जा एवं क्षमता रखता है जो असंभव कार्य को भी संभव बना देता है। इस मंत्र का जाप आपको आज केवल 108 बार करना है, परंतु यदि समय के अभाव के कारण या किसी भी अन्य कारण से आप इस मंत्र का 108 बार जाप नहीं कर सकते तो इसे अपने मोबाइल पर लगाकर केवल सुनिए। इस मंत्र को सुनने मात्र से भी आप पर महादेव की कृपा हमेशा बनी रहेगी। तो चलिए बिना किसी देरी के इस मंत्र की शुरुआत करते हैं। मंत्र है, हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव,
कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव
कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव
कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा
भूत्वा वरदानं प्रदीयतां मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव
कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव
कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव
कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा
भूत्वा वरदानं प्रदीयतां मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव
कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव,
कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव
कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव
कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम् मम जीवनस्य दुःखानि विमुक्तानि सन्तु।